भगवते वासुदेवाय। श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमा नृप भूयः पप्रच्छ कौरव्यो वासुदेवकथाधृतः। विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किञ्चकार ततो मुने चरितं तस्य राजर्षेरादिराजस्य सत्तम ब्रूहि मे श्रद्दधानाय विश्वक्सेनाश्रयो ह्यसौ। श्रुतस्य पुंसां सुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः यत्तद्गुणानुश्रवणं मुकुन्दपादारविन्दं हृदयेषु येषाम्। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्ष्णश्चरणोपधानं प्रहृष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातः स्वायम्भुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृद्वृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विधेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वगमुत्र च भवेद्गतिः। ब्रह्मोवाच प्रीतस्तुभ्यमहन्तादस्वस्तिस्ताद्वां क्षितीश्वर यन्निर्व्यलीकेन हृदा शाधिमेत्यात्मनार्पितम्। एतावत्यात्मजैर्वीरकार्या ह्यपचितिर्गुरौ शक्त्या प्रमत्तैर्गृह्येत सादरं गतमत्सरैः। सत्त्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य शासधर्मेण गाञ्यज्ञैः पुरुषं यजा। परं शुश्रूषणं मह्यं स्यात् प्रजारक्षया नृप भगवांस्ते प्रजाभर्तुर्हृषीकेशोऽनुतुष्यति। येषान्न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थाय यदात्मानादृतः स्वयम्। मनुरुवाच आदेशेऽहं भगवतो वर्तेयामि वसूदन स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो। यदोकः सर्वसत्त्वानां महीमग्नामहाम्भसि अस्या उद्धरणे यत्नो देवदेव्या विधीयताम्। मैत्रेय उवाच परमेष्ठी त्वपां मध्ये तथा सन्नामवेक्ष्य गाम् कथमेनां समुन्नेष्य इति दध्यौ धिया चिरम्। सृजतो मे क्षितिर्वार्भिः प्लाव्यमाना रसाङ्गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः। यस्याहं हृदयादासं स ईशो विदधातु मे इत्यभिध्यायतो नासा विवरात् सहसा नघ। वराहतो निरगादङ्गुष्ठपरिमाणकः तस्याभिपश्यतः खस्थः क्षणेन किल भारत। गजमात्रः प्रववृधे तदद्भुतमभोन्महत् मरीचिप्रमुखैर्विप्रैः कुमारैर्मनुना सह। दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा। किमेतत्सौकरव्याजं सत्त्वं दिव्यमवस्थितम् अहोबताश्चर्यमिदं नासायामे विनिःसृतम्। दृष्टोऽङ्गुष्ठशिरो मात्रः क्षणाद्गण्डशिलासमः अपि स्विद्भगवानेष यज्ञो मे खेदजन्मनः इति मीमांसतस्तस्य ब्रह्मणः सह सूनुभिः। भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः। ब्रह्माणं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन ककुभः प्रतिस्वनजता विभुः। निशम्यते घर्घरितं स्वखे दक्षयिष्णुमायामयसूकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृणन् स्म। तेषां सतां वेदवितानमूर्तिर्ब्रह्मावधार्यात्मगुणानुवादम्
विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश उत्क्षिप्तवालखचरः कठोरः सटा विधुन्वन् खररोमशत्वक् खुराहताभ्रस्सितदंष्ट्रयीक्षा ज्योतिर्बभासे भगवान् महीध्रः घ्राणेन पृथ्व्याः पदवीं विजिघ्रन् क्रोडापदेशस्वयमध्वराङ्गः करालदंष्ट्रोऽप्यकरालदृग्भ्यामुद्वीक्ष्य विप्रान् गृणतो विशत्कम् स वज्रकूटाङ्गनिपातवेगविशीर्णकुक्षिस्तनजन्नुदन्वान् उत्सृष्टदीर्घोर्म्यभुजैरिवार्तश्चुक्रोशयज्ञेश्वर पाहि मेति खुरैः क्षुरप्रैर्दरजंस्तदापवुत्पारपारन् त्रिपरूरसायाम् ददर्शगान् तत्र सुषुप्सुरग्रेयाञ्जीवधानीं स्वयमभ्यधत्त स्वदंष्ट्रयोद्धृत्य महीन्निमग्नां स उत्थितः संवृरुचेरसायाः तत्रापि दैत्यं गदया पतन्तं सुनाभसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्य विक्रमं सलीलजेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतीं बिभिन्दन् तमालनीलं सितदन्तकोट्याक्ष्मामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैर्विरिञ्चि मुख्या उपतस्थुरीशम् ऋषय ऊचुः जितं जितं ते जितयज्ञभावनत्रयीन्तनं स्वां परिधुन्वते नमः यद्रोमगर्तेषु निलिल्युरध्वरास्तस्मै नमः कारणसूकराजते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम् छन्दांसि यस्य त्वचि बर्हि रोमस्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम् सृक्तुण्ड आसीत् स्रुव ईशनासयोरिडोदरे चमसाः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणन्ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरं त्वं प्राजनीयोदयनीयदंष्ट्रः जिह्वाः प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयो सवोहिते सोमस्तु रेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलमन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावितज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूः स भूधरा यथा वनान्निस्सरतो दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दता धृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधाः कश्रद्दधीतान्यतमस्तव प्रभो रसाङ्गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वज विश्वविस्मये यो माययेदं ससृजेति विस्मयम् विधुन्वता वेदमयं द्विजं वपुर्जनस्तपः सत्यनिवासिनो वयम् सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वैवत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः यद्योगमायागुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिशम् मैत्रेय उवाच इत्युपस्थीयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः सलिले स्वखुराक्रान्त उपाधत्तावितावनिम् स इत्थं भगवानुर्वीं विश्वक्सेनः प्रजापतिः रसायालीलयोन्नीतामप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः
शृण्वीत भक्त्या श्रवजेत वोशतीं जनार्दनोऽस्याशु हृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभो किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयस्वयं विधत्ते स्वगतिं परःपराम् को नाम लोके पुरुषार्थसारवित्पुराकथानां भगवत्कथासुधाम् आपीय कर्णाञ्जलिभिर्भवापहामहो विरज्येत विना नरेतरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावानुवर्णने त्रयोदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।